प्रियाः श्रोतारः, आकाशवाण्याः सुविशिष्टायाः श्रव्यसंस्कृतपत्रिकायाः संस्कृतसाप्ताहिक्याः अभिनवे अङ्केऽस्मिन् भवतां समेषां हार्दिकं स्वागतम्, अभिनन्दनं च। भवतां सहृदयानां मनोविनोदकरम् अङ्कम् आदाय पुनरेकदा उपस्थितोऽस्मि अहं दिव्यानन्द झा। अयि संस्कृतिपोषकाः सुधियः श्रोतारः, अद्य सर्वादौ शृणुमः कुम्भोत्सवप्रभागे कल्पवासिनां विषये वृत्तविशेषमेकम्। तच्च प्रस्तौति अस्मदीया सहयोगिनी निधि तिवारी। भारतीय सनातन धर्मे महाकुंभ समये अनेके श्रद्धालवः कल्पवासं करोति, यस्य अर्थो विद्यते यत् एकमासपर्यन्तं संगमतटे निवसन् वेदानाम् अध्ययनं ध्यानं च करणीयमिति वर्तते। अधुना प्रयागराजनगरे अपि महाकुम्भमेलकम् आरभत, यस्मिन् कल्पवासानां महत्त्वं बहु अधिकं वर्तते। पौषमासस्य 11 दिनाङ्कात् माघमासस्य 12 दिनाङ्कपर्यन्तं कल्पवासः आचर्यते। सूर्यः मकरराशौ प्रविशति इत्यतः आरभ्यमानस्य मासस्य कल्पवासः कल्पस्य सदृशं पुण्यम् उत्पाद्यन्ते इति मन्यते, यत् ब्रह्मणः एकदिवसस्य समानं भवति। शास्त्राधारणेन कल्पवासस्य न्यूनतमकालः एकरात्रिः, 3 रात्रयः, मासत्रयं, वर्षत्रयं वा भवितुम् अर्हति। गंगा, यमुना, सरस्वती इत्येतासां नदीनां पवित्र संगमस्थाने 45 कोटिजनाः पवित्रस्नानम् आचरितवन्तः। शास्त्रीय विश्वासानुसारी पौषपूर्णिमायाः दिनाङ्काद् आरभ्य माघपूर्णिमायाः दिनाङ्कपर्यन्तं सम्पूर्णे मासे कल्पवासः आचर्यते। अस्मिन् महाकुम्भस्य कल्पवासः 13 जनवरीतः 12 फरवरीपर्यन्तं संगमतटे समाचरितः। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थितास्ति अस्मदीया सहयोगिनी सुषमा कुमारी। भारत कतर देशौ द्विपाक्षिक सम्बन्धान् सुदृढीकर्तुं रणनीतिक पारस्परिक सहभागितां च विवर्धयितुं सहमतौ जातौ। सऊदी अरबे रियादे उच्चस्तरीया वार्तायिका सम्पादिता अमेरिका रूस अधिकारिभिः यूक्रेन युद्धं समापयितुं वार्तादल नियुक्तये निर्णयो विहितः। केन्द्रेण पञ्जाब, उत्तराखण्ड, छत्तीसगढे च ग्रामीण स्थानीय निकायाः सुदृढीकरणाय 550 कोट्यधिक अनुदान राशिः अनुमोदितः। गुजरात प्रदेशे स्थानीय निकाय निर्वाचनेषु भारतीय जनता पार्टीति दलेन 68 आसनेषु 60 आसनानि विजितानि। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते देहरादूनस्थे DAV स्नातकोत्तर महाविद्यालये प्राध्यापकाः डॉक्टर रामविनयसिंह महाभागाः। सम्प्रति अस्मदीय सहयोगिन्या निधितिवारिणा साधितेन संवादमाध्यमेन जानीमः महाकुम्भविषयकं कतिपय ज्ञानविज्ञानरहस्यजातम्। प्रियाः श्रोतारः, अद्य अस्माभिः सह उपस्थिताः वर्तन्ते देहरादून नगरस्य DAV स्नातकोत्तर महाविद्यालये प्राध्यापकाः डॉक्टर रामविनयसिंह महाभागाः। एतैः विद्वद्भिः सह संवादाय उपस्थिताहं निधिः तिवारी। नमो नमः महोदयाय। अत्र आकाशवाण्यां भवतां स्वागतं व्याहरामि अहम्। महोदय, यथा महाकुम्भोत्सवः समग्रे हि भारतवर्षे सोत्साहं परिपाल्यते, तावत् अस्य महाकुम्भस्य माहात्म्यं किं वर्तते? कृपया स्ववचनैः प्रतिपादयतु। आम्, प्रथमं तावत् कुम्भोत्सवस्य शुभाशयान् समर्पयामि समेषां कृते। कुम्भोत्सवो हि नाम राष्ट्रस्य महापर्व इति। सम्पूर्णे देशे कापि अभिनवा जागरा जागर्ति कुम्भस्नान दर्शन विषये। जनाः जानन्ति न वा जानन्ति,
माहात्म्यं कुम्भपर्वणः तथापि तेषां हृदि विलक्षणा एव सदुत्साह प्रवृत्तिः प्रोच्छलति साम्प्रतम्। येन केन प्रकारेण ते साम्प्रतं प्रयागराजं समागत्य स्नातुमिहन्ते केवलम्। अयमुत्सवः कथं भवति, केनारब्धः, को लाभो भविष्यति अत्रागत्य इत्येतादृशाः प्रश्नाः गौणभूताः एव। तथापि महाकुम्भस्य माहात्म्यं किं वर्तते इति विषयमधिकृत्य किञ्चित् वच्मि। मान्याः, प्रथमं तावत् कुम्भ इति पदमेव अधिकृत्य किञ्चित् वच्मि, अनन्तरं माहात्म्यविषये। कुम्भ भूमिम् उम्भति पूरयति जलेन यः स कुम्भ इत्यनया व्युत्पत्त्या अभिधावृत्त्या कुम्भ इति पदस्य अर्थः घटो भवति, किन्तु लाक्षणिकवृत्त्या अस्य अर्थो जायते ज्ञानघट इति। तादृशो हि ज्ञानघटः यः स्वीयज्ञानामृततारल्येन निखिलं जगत् प्रपूरयति सिञ्चति वा स कुम्भः। अपरोऽयमर्थः दार्शनिकदृष्ट्या सर्वथा मान्यः विद्वद्वरेण्यैः। संस्कृतसाहित्ये अन्यत्रापि विविधेषु अर्थेष्वस्य पदस्य प्रयोगो लभ्यते विविधप्रसङ्गेषु। यथा एकत्र प्रयोगः वर्तते मस्तकार्थे कुम्भपदस्य प्रयोगः। कुम्भकर्णपुत्रस्यापि नामासीत् कुम्भ इति रामायणीया उक्तिः। वाल्मीकीय रामायणे एषा उक्तिः वर्तते। न केवलं रामायणे अपितु महाभारतेऽपि कुम्भपदस्य प्रयोगः वर्तते। अन्यत्रापि महाभारते एव कुम्भपदं विष्णुपदवाच्यमपि वर्तते। किमधिकं द्रोणद्वयपरिमाणमितेऽपि कुम्भ इति पदप्रयोगो दृश्यते मनुस्मृत्यादिषु ग्रन्थेषु। ज्योतिषशास्त्रे 12 राशि मध्ये कुम्भ राशिरिति नाम को न वेत्ति। योगशास्त्रेऽपि प्राणायाम प्रसंगे कुम्भक इति लभ्यते एव। एवं विज्ञायते यत् कुम्भ इति पदस्य विविधार्थाः साहित्ये प्रसिद्धाः। वैदिक साहित्ये प्रयुक्तं कुम्भ इति पदं कलशवाचकमेव, न पर्ववाचकम्। पुराणकाले पर्वरूपे विशेषतः अस्य प्रसिद्धिः अभवत् इति मन्ये। प्राक्तनकाले मुनिभिः आचार्यैः ज्ञान विज्ञान प्रचार प्रसाराय मुक्तिकामनया किं वा लोक कल्याण भावनया गंगा यमुना गोदावरी नर्मदा क्षिप्रादीनां नदीनां पावने तटे बहूनि ज्ञानसत्राणि आयोज्यन्ते स्म। तत्र तैः ऋषिभिः क्वचित् ज्ञानचर्चा, क्वचित् विमर्शः, क्वचित् आयुर्वेद चर्चा, क्वचित् च भगवत भक्ति प्रसंगः क्रियन्ते स्म। प्रसंगे अस्मिन्नेव प्रत्येकस्मिन् 12 वर्षे कुम्भपर्वणः आयोजनं लोके भवति इति मन्ये। आयोजनस्य अस्य महत्वात् बृहत्वादेव साम्प्रतम् इदं पर्व महाकुम्भ इति नाम्ना ख्यातं वर्तते। साहित्ये कुत्रापि महाकुम्भ इति प्रयोगो न विहितः, न लभ्यते च कुत्रापि। वेदाद् आरभ्य अद्यावधि पर्यन्तं समग्रे संस्कृतवाङ्मये कुम्भ विषये विभिन्नानि तथ्यानि समवलोक्यन्ते। यद्यपि वैदिक वाङ्मये प्रायः सर्वत्रैव कुम्भ इति पदं घटवाचकमेव, तथापि तात्पर्यत्वेन मनुष्याणां दैहिक संतापम् अपाकरणाय ऐहिकामुष्मिक सुख संपादनायैव कुम्भ इति बोद्धव्यम्। वैदिक वाङ्मयाद् व्यतिरिक्तं कुम्भ पर्वणो माहात्म्यं सविशेष दृष्ट्या वेदव्यास मुनि प्रणीतेषु पुराण ग्रन्थेषु उपलभ्यते। यत्र समुद्र मथन काले निर्गतानां रत्नानां क्रमे एव अमृतस्यापि समुद्गमं जातम्। अमृतोद्गम काले हि देवानां संकेतं संप्राप्य इंद्रपुत्रो जयन्तः तम अमृत कलशम् अपहृत्य पलायितवान्, किन्तु दैत्यैः सह प्रयत्नेन धृतः। अनन्तरं देवदानवयोर्मध्ये युद्धम् अभवत्। अमृत कलश प्राप्त्यर्थं 12 दिनपर्यन्तम् अस्मिन्नेव युद्ध प्रसंगे आहव प्रसंगे पृथिव्यां प्रयाग हरिद्वार उज्जयिनी नासिक प्रभृतिषु 4 स्थानेषु
अमृत कुंभात अमृत बिंदवो न्यपतन। देवलोकेपि 8 स्थानानि सन्ति यत्र अमृत निपातो भवति। एवं 4 स्थानेषु कुंभ पर्वण आयोजनं भवति। सूर्य चंद्र बृहस्पति संयोगेभ्यो भूतले देवलोके साम्प्रतं भवति न वा भवति इति न वेद्मि। एवमेव वक्तव्यं महात्म्य विषये महाकुंभस्य महात्म्यं किं वर्तते इति पुरातनी दृष्टिः। अस्तु, समीचीनं प्रतिपादितं भवता। महोदय, महाकुंभस्य काः विशेषताः वैश्विकपटले वर्तन्ते? यथा अहं जानामि, यतोहि यूनेस्को इत्यनेन संस्थानेनापि वैश्विकरिक्थत्वेन समुद्घोषितः, अपि च अनेके वैदेशिकाः पुण्ये पवित्रे च तीर्थराजे प्रयागराजे संगमे पुण्यावगाहनं समाचरन्ति। तावत् अस्यां दिशि स्वविचारान् प्रकटयतु कृपया भवान्। आम् महोदया, महाकुंभस्य काः विशेषताः सन्ति साम्प्रतं वैश्विकपटले इति नूनमेव ज्ञेयम्। जानन्त्येव जनाः यत् अस्माकीने भारते यानि कानि च पर्वाणि सन्ति तानि सर्वाण्येव वैज्ञानिकदृष्टिसंवलितान्यपि सन्ति, न केवलं कपोलकल्पनाभूतानि। अतएव धर्मादिसाधनोपायैः बहिरन्तः प्रसादनं कृत्वा ऋषयः आचार्याः विश्वमानवतायाः हितार्थमेव सर्वत्रैव प्रयतमानाः दृश्यन्ते। अनेनैव व्यापकचिन्तनवैषद्येन विश्वस्मिन्नपि विश्वे जनाः समाकृष्टाः भवन्ति भारतं प्रति। कुंभ पर्व विषयेपि विश्वमानवतायाः कृते प्रसृता प्रशस्ता च सनातनी प्रवृत्तिरेव कारणभूता। वैश्विक जगति वर्तते केवलम् आर्थिक समृद्धिः, मानसिक समृद्धिः, मानसिक शान्तिर्न, किन्तु मानव जीवनाय संजीवनीभूतं तत्त्वं वर्तते शान्ति तत्त्वं। किन्तु शान्तिः न प्राप्तुं शक्यते धनमाध्यमेन। कठोपनिषद् वचनं वर्तते, न वित्तेन तर्पणीयो मनुष्यः। अतः पाश्चात्यदेशीयाः जनाः केवलं शान्तिलाभाय एव समस्तमपि स्वीयं वित्तं परिहाय भारतवर्षं समागत्य आत्मानं धन्यं कुर्वाणाः लक्ष्यन्ते। कुंभ पर्वणि पाश्चात्यदेशीयानां भक्तिभावं विलोकयन्तु तावत्। कीदृशं विलक्षणं दृश्यं प्रतीयते तत्र तीर्थराजप्रयागे तेषां भक्तिसम्पूर्णानां जनानां वैदेशिकानां। जानन्त्येव सर्वे यत् वैश्विकमानचित्रे बहूनां देशानां समग्रामपि संख्यां समायोज्य या संख्या भवति तामपि अतिक्रम्य केवलं तीर्थराजप्रयागे जनाः स्नात्वा स्वगृहं प्राप्तवन्तः सन्ति। एतादृशं दृश्यं न कुत्रापि अन्यत्र द्रष्टुं शक्यते सम्पूर्णे काश्यपीतले। अतएव वैदेशिकाः आगच्छन्ति तीर्थराजप्रयागे स्नातुं, द्रष्टुं, अनुभवितुं च कुंभस्य विलक्षणं पारलौकिकं महात्म्यम्। अस्तु महोदय, भवता प्रदत्ताय समयाय धन्यवादः महोदये। नमो नमः। सादरं धन्यवादाः निधि महोदयाः। आचार्याणां डॉक्टर रामविनयसिंह महाभागानां वचनानि श्रुत्वा जाताः वयं नितराम् आप्लाविताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृतदिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृतसंवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयेन 7 दिवसीया राष्ट्रिया पाण्डुलिपि विज्ञान कार्यशाला समायोज्यते। इयं कार्यशाला शुक्रवासरे फेब्रुवरी 21 आरब्धा। उत्तरप्रदेश संस्कृत संस्थानेन शुक्रवासरे फेब्रुवरी 21 व्याख्यानसंगोष्ठी आयोजिता। अस्यां संगोष्ठ्यां प्रोफेसर राजेन्द्र त्रिपाठिना सर्वसिद्धिप्रदः कुम्भः इति विषयः विशदीकृतः। बिहारस्य गया जनपदस्थे ब्रजभूषण संस्कृत महाविद्यालये संस्कृत संस्कृति संवर्धन व्याख्यानम् आयोजितम्। इदं व्याख्यानं सोमवासरे फेब्रुवरी 17 दिनाङ्के समायोजितम्। राजस्थान संस्कृत अकादम्या प्रायोजिते माघ महोत्सवे राजकीय महाराजाचार्य संस्कृत महाविद्यालयेन मंगलवासरे फेब्रुवरी 11 दिनाङ्के विशिष्टं व्याख्यानम् आयोजितम्। अत्रावसरे प्रोफेसर सुज्ञान कुमार बाहन्ती सारगर्भितं व्याख्यानम् उपस्थापयत्।
अयि रसिकाः श्रोतारः, जानीमो वयं यद् बालाः कियन्तः रुचिमन्तः भवन्ति कथासु। पुनः यदि सा कथा पञ्चतन्त्रात् भवेत् तर्हि आनन्दः द्विगुणितः भवति खलु। तर्हि कीदृशी प्रतीक्षा? एहि शृणुमः बालमनोवल्लरी प्रभागे रुचिकराम् एकां कथाम्। तां च मनोहरशैल्या प्रस्तौति निधि झा। अयि मे प्रियाः बालाः, अद्य अहम् एकां कथां श्रावयामि। कर्कटकस्य उपायः। कस्मैश्चित् वने कश्चन वटवृक्षः आसीत्। तस्मिन् बहवः बकाः वासं कुर्वन्ति स्म। वृक्षस्य कोटरे एकः कृष्णसर्पः अपि वासं करोति स्म। एकदा कृष्णसर्पः एकस्य बकस्य शावकान् खादितवान्। तदा सः बकः अत्यन्तं दुःखितः अभवत्। सः एकस्य सरोवरस्य तीरम् आगत्य नेत्राभ्याम् अश्रूणि मुञ्चन् स्थितवान्। तदा एकः कर्कटकः तं पृष्टवान्, माम किमर्थं भवान् रोदनं करोति इति। तदा बकः उक्तवान्, कृष्णसर्पः मम शावकान् खादितवान्, अतः अहं दुःखितः अस्मि। तस्य दुष्टसर्पस्य मारणार्थं भवान् एकम् उपायं वदतु इति। तदा कर्कटकः चिन्तितवान्, वस्तुतः एषः बकः अस्माकं जातिवैरी, अतः अहं कृष्णसर्पं मारयितुं तादृशम् उपायं वदामि येन बकस्य अपि मरणं भवेत् इति। अनन्तरं सः उक्तवान्, माम भवान् एतस्य नकुलस्य बिलद्वारतः कृष्णसर्पस्य कोटरपर्यन्तमपि मत्स्यखण्डान् प्रक्षिपतु। नकुलः तेन एव मार्गेण आगत्य कृष्णसर्पं मारयिष्यति इति। बकः तथैव कृतवान्। नकुलः मत्स्यखण्डान् खादन् अग्रे अग्रे आगत्य कृष्णसर्पस्य कोटरं दृष्टवान्। कृष्णसर्पं मारितवान्। अनन्तरं शनैः शनैः तस्मिन् वृक्षे स्थितान् सर्वान् बकान् अपि मारितवान्। धन्यवादः। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं मौलिकाधिकारविषयकं संस्कृत हिन्दी गुजराती भाषा संगमम्। प्रथमं वाक्यमस्ति, अस्माकं संविधानेन अस्मभ्यं 6 मौलिकाधिकाराः प्रदत्ताः। पहला वाक्य है, हमारे संविधान ने हमें 6 मौलिक अधिकार दिए हैं। गुजराती में आपना बंधारणे आपणे 6 मूलभूत अधिकारो आप्या छे। द्वितीयं वाक्यमस्ति, संविधानस्य तृतीये भागे 12तः 35 पर्यन्तानुच्छेदाः मौलिक अधिकार संबद्धाः सन्ति। दूसरा वाक्य है, संविधान के भाग 3 में 12 से 35 अनुच्छेद मौलिक अधिकारों से संबंधित है। गुजराती में બંધારણના ભાગ 3માં કલબારથી 35 મૂળભૂત અધિકારો સાથે વ્યવહાર કરે છે। તૃતીયં વાક્યમસ્તિ, મૌલિકાધિકારાः संयुक्त राज्य अमेरिकायाः संविधानात् स्वीकृताः। तीसरा वाक्य है, मौलिक अधिकारों को संयुक्त राज्य अमेरिका के संविधान से लिया गया है। गुजराती में संयुक्त राज्य ઓફ અમેરિકાના બંધારણમાંથી મૂળભૂત अधिकारो લેવામાં આવ્યા છે। धन्यवादाः। प्रियाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्ना। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृतसाप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतोऽस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।